महापण्डितः। चक्रधरपुरे चक्रपाणिः नाम युवकः कश्चन आसीत्। बाल्ये एव तदीयौ मातापितरौ दिवङ्गतौ। अतः सः अधिकम् अध्ययनं कर्तुं न शक्तवान्। तथापि पञ्चाङ्गं दृष्ट्वा विवाहप्रयाणादिमुहूर्तान् ज्ञातुं सः शक्नोति स्म। शिष्याणां गृहं गत्वा पौरोहित्यं कुर्वन् गृहम् आगतान् मुहूर्त्यादिकं च वदन् सः सामान्यं जीवनं यापयति स्म। आबाल्यात् कवितारचनायाः गानस्य च अभ्यासः आसीत् तस्य। यदा विरामः भवति तदा सः ग्रामसभायाः पुरतः उपविश्य स्वकविताः मन्दस्वरेण गायन् सन्तोषम् अनुभवति स्म। यदा पण्डिताः मिलन्ति तदा सः तेभ्यः छन्दसाम् अलङ्काराणां रीतिगुणादीनां च विवरणं जानाति स्म। अतः तदीयाः रचनाः श्रोतृषु प्रभावं जनयितुं समर्थाः आसन्। कदाचित् तस्मिन् ग्रामे वसतिं कृतवान् कश्चन कविः चक्रपाणिम् अवदत्, भवान् उत्तमः कविः यथा तथा उत्तमः गायकः अपि। यावत् आश्रमः न प्राप्यते तावत् कविप्रतिभायाः प्रसारः विकासः वा न भवति। अतः भवता राजाश्रयं प्राप्तुं प्रयत्नः करणीयः। राजाश्रयः सकृत् प्राप्तः चेत् भवतः जीवनं सुखमयं भविष्यति। जनानां सम्मानः भवता प्राप्यते। भवदीया काव्यप्रतिभा विशेषतः विकसिता भविष्यति अपि इति। एतत् श्रुत्वा नितरां प्रभावितः चक्रपाणिः अनन्तरदिने एव राजाश्रयप्राप्त्यर्थं राजधानीं प्रति प्रस्थितवान्। राजधानीप्राप्तिः पूर्वम् एव सन्ध्याकालः प्राप्तः। अतः सः कञ्चित् ग्रामं प्राप्य वासार्थं धर्मशालायाः अन्वेषणम् आरब्धवान्। एवम् अन्वेषणसमये सः गृहस्य पुरतः उपविष्टवन्तम् एकं मध्यवयस्कं पृष्टवान्, अत्र धर्मशाला कापि किं लभ्येत वासार्थम् इति। सः चक्रपाणेः वेशभूषादिकं दृष्ट्वा अवदत्, केशवाचार्यः इति मम नाम। अहम् अपि पुरोहितः अस्मि। अतः किं धर्मशालान्वेषणेन अद्य रात्रौ मम गृहे एव वसतु भवान्। तेन अस्माकं सन्तोषः एव इति। चक्रपाणिः एतं प्रस्तावं ससन्तोषम् अङ्गीकृतवान्। केशवाचार्यः तम् अन्तः नीत्वा वृद्धपितुः परिचयं कारितवान्। चक्रपाणेः कुलगोत्रादिकं ज्ञात्वा सः वृद्धः, भवान् अस्माकं दूरबन्धुः एव। अतः भवान् कानिचन दिनानि अत्रैव वसतु नाम। अस्माभिः सह सञ्चरन् पौरोहित्यादिकं कृत्वा धनम् अनुभवं च सम्पादयतु। अनन्तरं राजाश्रयसम्पादनार्थं राजधानीं गच्छतु इति उक्तवान्। तावता केशवाचार्यस्य पुत्री स्वातिः आगत्य वदत्, तात, अन्नादिकं परिविष्टम् अस्ति, पिता भवन्तौ भोजनार्थम् आह्वयति इति। वृद्धः स्वात्यै चक्रपाणेः परिचयम् उक्त्वा, एषः आस्थानकवित्वं प्राप्तुं राजसमीपं गन्तुम् इच्छति इति। तदा स्वातिः हसन्ती उक्तवती, राजास्थाने एतावता एव त्रयः कवयः सन्ति। एकः सायङ्कालीनः कविः, अपरः दिनसम्बन्धी कविः, अन्यः रात्रिसम्बन्धी कविः। अयं चक्रपाणिः कस्य कालस्य सम्बन्धी इति। चक्रपाणिः झटिति एतस्य गूढप्रश्नस्य आशयम् अवगच्छन् गूढशैल्या उत्तरम् अवदत्, मया आदौ ते त्रयः द्रष्टव्याः। अनन्तरं यदि ते त्रयः अनुमन्यन्ते तर्हि अहं वर्तमानकालस्य कविः भवितुम् इच्छामि इति। चक्रपाणि स्वात्योः गूढसम्भाषणं गूढचरद्वारा राजा अपि ज्ञातवान्। राजा क्षत्रजनानाम् अभिज्ञानार्थं देशे सर्वत्र गूढचरान् नियोजितवान् आसीत्। ते देशस्य सर्वेभ्यः कोणेभ्यः विविधाः वार्ताः आनयन्ति स्म। तादृशगूढचराणां द्वारा तयोः सम्भाषणं यथास्थितिं ज्ञातवान् राजा।
तयोः सम्भाषणस्य तात्पर्यं तेन न अवगतम्। सः आस्थानस्य त्रीन् अपि कवीन् एतद्विषये पृष्टवान्। ते क्रोधेन उक्तवन्तः, महाराज, तौ एतस्मिन् सम्भाषणे अस्माकं विषये अपमानजनकं शब्दं प्रयुक्तवन्तौ स्तः। दिनस्य कवि नाम द्यूतकारः इत्यर्थः, रात्रिकविः नाम व्यभिचारी इत्यर्थः, सायङ्कालकविः नाम चोरः इति तात्पर्यम्। अस्मद्विषये एतादृशशब्दस्य प्रयोगः निश्चयेन अपमानकरः खलु इति। राजा अनन्तरदिने चक्रपाणिं स्वातिं च आस्थानम् आनाय्य, भवद्भ्याम् अस्माकं कवीनां विषये मिथ्यारोपः कृतः। स च आरोपः यदि सप्रमाणं न दृढीक्रियते तर्हि भवतोः कठोरदण्डनं भविष्यति इति अवदत्। चक्रपाणिः स्वातिः च पूर्वम् एव निश्चितवन्तौ आस्तां यत् राज्ञे कीदृशम् उत्तरं दातव्यम् इति। अतः चक्रपाणिः राजानं विनयेन प्रणम्य अवदत्, महाराज, दिनकविः इत्यस्य अर्थः यस्मिन् द्यूतप्रसङ्गः प्राधान्येन अस्ति तस्य महाभारतस्य कविः इति। सीताहरणगाथायां तन्नाम रामायणकथायां यः निपुणः सः सायङ्कालीनकविः। संयोगवियोगादि शृङ्गारकथाभिः युक्तायां श्रीकृष्णकथायां तन्नाम भागवतकथायां यः निपुणः सः रात्रिकविः इति उच्यते। एवम् एते त्रयः अपि एकैकस्य महाग्रन्थस्य विषये अपारज्ञानवन्तः। यदि एते मम योग्यताम् अङ्गीकुर्युः तर्हि एव मम पण्डितत्वं प्रमाणीकृतं भवति। ततः राजाश्रयः अपि मया प्राप्येत। अयम् एव अंशः मम स्वात्याः च वार्तालापस्य विषयः आसीत् इति। चक्रपाणेः विवरणं श्रुत्वा त्रयः अपि कवयः नितरां सन्तुष्टः। ते उक्तवन्तः, भवतोः वार्तालापस्य तात्पर्यम् अवगच्छन्तः अपि वयं तस्य अन्यम् एव अर्थं निरूपितवन्तः। गूढार्थोपेतस्य सम्भाषणस्य तात्पर्यं भवन्मुखतः एव निर्गच्छतु, तत् राजा शृणोतु, भवन्तं च सः प्रत्यक्षं पश्यतु, ततः भवतः योग्यता निरूपिता भवतु इति अस्माकम् आशयः आसीत् इति। राजा चक्रपाणिं यथोचितं सकृत्य आस्थानकविपदे नियुक्तवान्। अल्पे एव काले चक्रपाणि स्वात्योः विवाहः प्रवृत्तः। चक्रपाणिः सुन्दराणि काव्यानि रचयन् कालान्तरे महाकवित्वेन विख्यातः अभवत्। कथा समाप्ता।